अथ समर्पणपद्धतिः चतुर्थी श्रीमान्वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि भजामःपादुकेयाभ्यां भरतस्याग्रजस्तदा प्रायः प्रतिप्रयाणाय प्रास्थानिकमकल्पयत् भजामःपादुकेयाभ्यां भरतस्याग्रजस्तदा प्रायः प्रतिप्रयाणाय प्रास्थानिकमकल्पयत् राज्यं विहाय रघुवंशमहीपतीनां पौरांश्च पादरसिकान् पृथिवीञ्च त्वामे बहन्त चरणा वनिशम्प्रयास्यन् आलम्बत प्रथममुत्तरकोसलेन्द्रः प्राप्ते प्रयाणसमये मणिपादरक्षे पौरानवेक्ष्य भवति करुणप्रलापान् मञ्जुप्रणादमुखरा विनिवर्तनार्थम् रामं पदग्रहणपूर्वमयाचते वा मत्पातृणाय भरतो मणिपादरक्षे रामेण तां विरहतां रघुराजधानीं त्वामेवसप्रणयमुज्जयिनीमवन्तीं मेने महोदयमयीम् मधुरामयोध्याम् रामात्मनः प्रतिपदं मणिपादरक्षे विश्वम्भरस्य वहनेन परीक्षितां त्वां विश्वस्य देवि वहने विनिवेशयिष्यन् विस्रब्धये वभरतः भरतः भवती ययाचे भक्त्या परं भवतु तद्भरतस्य साधोः त्वत्प्रार्थनं रघुपतौ मणिपादरक्षे केनाशयेन स मुनिः परमार्थदर्शी भद्रयदे विजगतां भवतीमबादीत् रामे वनं व्रजति पङ्क्तिरथे प्रसुप् ते राज्यापवादचकिते भरते तदानीम् आश्वसयेत्कैव कोसलवासिनस्तान् सीते वचेत्त्वमपि साहसवृत्तिरासीः पादवनिप्रभवतो जगतां त्रयाणां रामादपि मधिका नियतम् प्रभावात् नो चेत् कथं नो भरतस्य तमेव लिप्सोः प्रत्ययनम् परिपणम् भवती भवित्री मन्ये नियुज्य भवतीम् मणिपादरक्षे पार्ष्णिग्रहस्य भरतस्य निवारणार्थं रत्नाकरं सपदि गोष्पदयन् विजिज्ञे रामः क्षणे नरजनीचरराजधानीं पादाबनिप्रभुतरानपराधवर्गान् सोढुं क्षमा त्वमसि मूर्तिमतीक्षमैव विहाय निहताः परिपन्थिनस्ते देवेन दशरथिना दशकण्ठमुख्याः वाक्ये गरीयसि पितुर्विहितेऽप्यतृप्त्या मातुर्मनोरथमशेषमवन्ध्ययिष्यन् मन्ये तदा रघुपतिर्भरतस्य सेने मातस्त्वयैव मणिमौलिनिवेशलक्ष्मीं पादाम्बुजद्विगणितां परमस्य पुंसः त्वामादरेण विनिवेश्य जटा कलापे अङ्गीचकारभरतो मणिपादरक्षे गङ्गाधिरूढशिरसो गिरिशस्य कान्तिम् अविकलमधिकर्तुं रक्षणे सप्तलोक्याः लोक्याः रघुपतिचरणेन भावा अभजत भरतस्त्वा मञ्जसा पादरक्षे मणिमकुटनिवेशत्यागधन्येन मा मूर्ध्ना इयमविकलयोगक्षेमसिद्ध्यै प्रजानाम् अलमिति भरतेन प्रार्थितामादरेण रघुपतिर्वधिरोहन् अभ्यषिञ्चत्स्वयं त्वां चरणनखमणीनां चन्द्रिका निर्झरेण प्रणयिनि पदपद्मे गाढमाश्लिष्यति त्वां विधिसुतकथितं तत् वैभवं ते विदन्तः अनुदिनमृषयस्त्वाम् अर्चयन्त्यज्ञगारे रघुपतिपदरक्षे रामगिर्याश्रमस्थाः नियतमधिरुरोहत्वामनाधेयशक्तिम् निजचरणसरोजे शक्तिमाधातुकामः स कथमितरथा त्वाम् न्यस्य रामो विचह्रे भूमौ दण्डकारण्यभागे रघुपतिपदपद्माद्रत्नपीठे निवेष्टुं भरतशिरसि लग्नाम् प्रेक्ष्यपादावनित्वां परिणतपुरुषार्थः

मूर्ध्वा वहन्मूर्तिमतीमिवाज्ञा यद्भ्रात्रे भरतय रङ्गपतिना रामत्वमातस्थुषा नित्योपास्य निजाङ्घ्रि निष्क्रयतया योगक्षेमवहं योगक्षेमवहंसमस्तजगतां यद्गीयते योगिभिः पादप्रणमिदं पितं पच कथा मन्नाय मे निन्नुतां भरतस्येव ममापि प्रशमित विश्वापपाददुर्जाता शेषेव शिरसि नित्यं विहरतु रघुवीरपादुके भवती भरतस्येव ममापि प्रशमित विश्वापवाद दुर्जाता वशिरसि नित्यं विहरतु रघुवीरपादुके भवति इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समर्पणपद्धतिः चतुर्थी कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः